सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः विवृत्य नयने क्रूरे जानकीमन्ववैक्षत नीलजीमूतसङ्काशो महाभुजशिरोधरः सिंहसत्त्वगतिः श्रीमान् दीप्तजिह्वाग्रलोचनः चलाग्रमुकुटप्रांशुश्चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरस्तप्ताङ्गदविभूषणः श्रोणिसूत्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनद्धेन भुजगेनेव मन्दरः ताभ्यां स परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः सुषुभे अचलसङ्काशः शृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्याम् अशोकाभ्यामिवाचलः स कल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशान चैत्यप्रतिमो भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः उवाच रावणः सीतां भुजङ्गैव निश्वसन् अनयेनाभिसम्पन्नम् अर्थहीनम् अनुव्रते नाशयाम्यहमद्य त्वां सूर्यसन्ध्यामिवौजसा इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्धिदेशस्ततः सर्वा राक्षसी घोरदर्शनाः एकाक्षीम् एककर्णां च कर्णप्रावरणां तथा गोकर्णीम् अस्तिकर्णीं च लम्बकर्णीम् अकर्णिकाम् अस्तिपाद्यश्वपाद्यौ च कोपादीं पादचूलिकाम् एकाक्षीम् एकपादीं च ऋतुपादीम् अपादिकाम् अतिमात्रशिरोग्रीवाम् अतिमात्रकुचोदरीम् अतिमात्रास्य नेत्रां च दीर्घजिह्वाम् अजिह्विकाम् अनासिकां सिंहमुखीं गोमुखीं सुकरीमुखीं यथा मद्वशगा सीता क्षिप्रं भवति जानकी तथा कुरुत राक्षस्य सर्वा क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्तयद वैदेहीं दण्डस्योद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्र पुनः पुनः काममन्योपरीतात्मा जानकीं पर्यतर्जयत् उपगम्य तदक्षिप्रं राक्षसी धान्यमालिनी परिष्वज्य दशग्रीवम् इदं वचनमब्रवीत् मया क्रीड महाराज सीतया किं तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वर नूनमस्या महाराज स दिव्यान् भोगसत्तमान् विददाद्यमरश्रेष्ठस्तव बाहुबलार्जितान् अकामां कामयानस्य शरीरमुपतप्यते इच्छन्तीं कामयानस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्य समुक्षिप्तस्ततो बली प्रहसन्मेघसङ्काशो राक्षसः स न्यवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्भास्करवर्णाभं प्रविवेश निवेशनं देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः परिवार्य दशग्रीवं विविशुस्तद्गृहोत्तमं स मैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिभत्स्य रावणः विहाय सीतां मदनेन मोहितः
स्वमेव वेश्म प्रविवेश भास्वरम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे द्वाविंशः सर्गः।